नमस्कार वैद्य समूह। मैं वैद्य मयूर सुराना पारायण की श्रृंखला में आपका सहर्ष स्वागत करता हूँ। एक दो मिनट में जो नए से सुन रहे हैं उनके लिए बता दूँ, पारायण एक अनूठा तरीका है पूरे के पूरे चरक को, पूरे के पूरे आयुर्वेद को आपके अंदर, आपके सिस्टम में डाउनलोड करने का। सिर्फ बुद्धि होना, इंटेलिजेंस होना ये काफ़ी नहीं होता है, उसके साथ भावना का लगाव, इमोशनल इंटेलिजेंस जिसे कहते हैं या स्पिरिचुअल इंटेलिजेंस जिसे कहते हैं, वो बहुत ज़रूरी है विजडम के प्रकटीकरण के लिए। तो पारायण एक ऐसा तरीका है जिसमें हम विनम्रता गुण लाते हैं, हमारी फ्रीक्वेंसीज को स्पर्शनेन्द्रिय के माध्यम से, श्रोत्रेंद्रिय के माध्यम से, चक्षुरेंद्रिय के माध्यम से कनेक्ट करते हैं उन फ्रीक्वेंसीज से जिन फ्रीक्वेंसीज के माध्यम से उन्होंने ये शब्द कहे थे उस समय में। तो फर्ज कीजिए कि मात्रा शीतीय अध्याय जब उन्होंने कहा था, व्याख्या श्यामः, जब अग्निवेश को उन्हें बातें आत्रेय ऋषि ने बताई थी, तब उनमें जो फ्रीक्वेंसीज थी, तब जो सात्विकता थी, तब जो यूनिवर्सल एनर्जीज उन्हें उनसे कुछ अच्छा कराना चाह रही थी, तो उन फ्रीक्वेंसीज से, उन शब्दों से हम जुड़ सकते हैं और उसे उस स्तर तक जुड़ने का एक तरीका है पारायण। जब हम अत्यंत भक्तिभाव से अपनी उंगलियों को उन शब्दों पर से फेरते हैं और उन शब्दों का उच्चारण करते हैं अत्यंत सात्विकता से, तो हम यूनिवर्सल की उन एनर्जी से कनेक्ट हो जाते हैं जो हमारी सबकॉन्शियस माइंड को एक्टिवेट करती है, जो हमारी स्पिरिचुअलिटी को एक्टिवेट करती है। और उस स्पिरिचुअलिटी के बेसिस पर, उस सबकॉन्शियस माइंड की एक्टिवेशन के ऊपर हमें हर किस्म की सिद्धि जो है वो प्राप्त होने में मदद होती है। पारायण के पूर्व और बाद में हमें आतुर रक्षा स्तोत्र बोलना होता है, जो कि सुश्रुत सूत्र स्थान पंचम अध्याय में दिया है। इस स्तोत्र का महात्म्य यह है कि ये लोक पुरुष साम्य सिद्धांत का एक स्तोत्र है, जिसमें सभी देवताएं किस प्रकार से हमारे शरीर के एक एक अवयव को रिप्रेजेंट करती है वो बताया गया है। तो अत्यंत भक्तिभाव से और इस अनुकंपा के साथ, इस भावना के साथ कि इस आतुर रक्षा स्तोत्र से विश्व का हर एक प्राणी, अणु से लेकर रेणु तक, हर एक प्राणी जो तन मन हृदय से त्रस्त है वो स्वस्थ हो जाए, इस भावना के साथ उस आतुर रक्षा स्तोत्र को हमें बोलना है। प्रथम बोलना है, फिर पारायण के 4 अध्याय बोलने हैं, फिर बाद में फिर से आतुर रक्षा बोलकर इस संपुट से हर रोज़ का पारायण करना है। इस तरीके से हम 30 दिन तक जाएंगे, जिसमें 120 अध्याय का यानी कि संपूर्ण चरक संहिता का पारायण हम करने वाले हैं। तो आइए शुरू करते हैं स्वस्थ चतुष्क को। पंचमोऽध्यायः। अथातो मात्राशीत्यम् अध्यायं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। मात्राशी स्यात् आहारमात्रा पुनरग्निबलापेक्षिणी, यावद् अस्य क्षणम् अशितम् अनुपहत्य प्रकृतिं यथा कालं जरां गच्छति तावदस्य मात्रा प्रमाणं वेदितव्यं भवति। तत्र शालिषष्टिकमुद्गलावक पिञ्जल एन शश शरव शंबरादीनि आहारद्रव्याणि प्रकृति लघुनि अपि मात्रापेक्षिणी भवन्ति। तथा पिष्ट इक्षुक्षीरविकृति तिलमाशानुपोदक पिशितादीनि आहारद्रव्याणि प्रकृति गुरुणि अपि मात्रामेव अपेक्षन्ते। न च एवम् उक्ते द्रव्ये गुरुलाघवमकारणं मन्येत। लघूनि हि द्रव्याणि वायवग्निगुणबहुलानि भवन्ति, पृथ्वी सोमगुणबहुलानि इतराणि, तस्मात् स्वगुणादपि लघून्य अग्निसन्दूषणस्वभावानि अल्पदोषाणि च उच्यन्ते अपि सौवित्योपयुक्तानि गुरूणि पुनर्न अग्निसन्दूषणस्वभावानि असामान्यात्, अतश्च अतिमात्रं दोषवन्ति सौहित्योपयुक्तानि अत्र व्यायाम अग्निबलात् स एषा भवन्ति अग्निबलापेक्षिणी मात्रा। न च उपेक्षते द्रव्यं द्रव्यापेक्षया च त्रिभाग सौहित्यम अर्धसौहित्यम वा गुरूणाम उपदिश्यते। लघूनाम अपि च न अतिसौहित्यम अग्नेर्युक्त्यर्थम्। मात्रावत् अशनम अशीतलम उपहत्य प्रकृतिं बलवर्ण सुखायुषा योजयति उपयोक्तारम अवश्यम इति भवन्ति चात्र गुरुपिष्टमयं तस्मात् तण्डुलां पृथुकान् अपि न जातु भुक्तवान् स्वादेत् खादेत् अमात्रं खादेत् बुभुक्षिताः। वल्लूरं शुष्कशाकानि शालुकानि बिसानि च न अभ्यसेत् गौरवात्मांसं कृशं न एव उपयोजयेत्। कूर्चकांश किलाटांश शौकरं गव्यमाहिषे मत्स्यान् दधि च माशांश यवकांश न शीलयेत्। षष्टिकाच्छालिमुद्गांश सैन्धव अमलके यवान् अन्तरिक्षं पयस्सर्पिर्जाङ्गलं मधुचाभ्यासेत्। तच्च नित्यं प्रयुञ्जीत स्वास्थ्यं येन अनुवर्तते अजातानां विकाराणाम् अनुत्पत्ति करञ्चयत्।
अतः ऊर्ध्वं शरीरस्य कार्यम् अक्ष अञ्जनादिकं स्वस्थवृत्तिम् अभिप्रेत्य गुणताः सम्प्रवक्ष्यते। सव्वीर अञ्जनं नित्यं हितम् अक्षिणोः प्रयोजयेत्। पञ्चरात्रे अष्टरात्रे वा श्रावणार्थे रसाञ्जनं चक्षुस्तेजोमयं तस्य विशेषात् श्लेष्मतो भयं। ततः श्लेष्महरं कर्म हितदृष्टे प्रसादनं। दिवा तत् न प्रयोक्तव्यं नेत्रयोस्तीक्ष्णमञ्जनं। विरेकदुर्बला दृष्टिरादित्यं प्राप्य सीदति। तस्मात् श्राव्यं निशायां तु ध्रुवम् अञ्जनम् इष्यते। यथा हि कनकादीनां मलीनां विविधात्मनां धौतानां निर्मला शुद्धिस्तैलचैलकचादिभिः एवं नेत्रेषु मर्त्यानाम् अञ्जनाश्चोतनादिभिः दृष्टिर्निराकुला भाति निर्मले नभसिन्धुवत्। हरेणुकां प्रियङ्गुं च पृथ्वीकां केशरं नखं रिबेरं चन्दनं पत्रं त्वगेलो उशिरपद्मकं व्यामकं मधुकं मांसि गुग्गुलो अपगुरु शर्करं निग्रोध उदुम्बराश्वत्थ प्लक्षलोद्रत्वजा शुभाः वन्यं सर्जरसम्मुस्तं शैलेयं कमलोत्पले श्रीवेष्टकं शल्लकिञ्च शुकबर्हम् अथापि च पिष्टालिम्पे शरेशिकां ताम्बर्ति यवसन्निभाम् अङ्गुष्ठसंहितां कुर्याद् अङ्गुलसमाभिषक् शुष्कां निर्गर्भां ताम्बर्ति धूमनेत्रार्पितं नरः स्नेहाक्तम् अग्निसम्प्लुष्टा पिबेत् प्रायोगिकीं सुखाम् वसाघृतमुदुच्छिष्टैर्युक्तैर्युक्तैर्वरौषधैः वर्तिं मधुरकैः कृत्वा स्नेहिकीं धूममाचरेत्। श्वेता ज्योतिष्मती चैव हरितालं मनःशिला गन्धाश्चाकुरूपपत्राद्या धूमं मूर्धविरेचने। गौरवं शिरसः शूलं पीनसर्धावभेदकौ कर्णाक्षि शूलं कासश्च हिक्काश्वासौ गलग्राः दन्तदौर्बल्यमास्रावाः श्रोत्रघ्राणाक्षिदोषजाः पुतिघ्राणगस्य गन्धश्च दन्तशूलम् अरोचकः हनुमन्याग्रहकण्डुक्रिमयः पाण्डुतामुखे श्लेष्मप्रसेको वैश्वर्यं गलशुण्डी उपजिह्विका खालित्यं पिञ्जरत्वं च केशानां पतनं तथा शवतुश्च बुद्धिर्मोहोऽतिनिद्रता धूमपानात् प्रशाम्यन्ति बलं भवति चाधिकं शिरोरुहकपालानाम् इन्द्रियाणां स्वरस्य च न च वातकभात्मनो बलिनोऽप्य ऊर्ध्वजत्रुजाः धूमवक्रकपाणस्य व्याध्याः स्युषिरोगताः प्रयोगपाणे तस्याष्टौ कलाः सम्परिकीर्तिता वातश्लेष्मसमुत्क्लेशा कालेषु एषु हि लक्ष्यते स्नात्वा भुक्त्वा समुलिख्य क्षुत्वा दन्तात् निगृह्य च नावन् अञ्जननिद्रान्ते च आत्मवान् धूमपो भवेत् यथा वातकफात्मनो न भवन्ति ऊर्ध्वचतुर्जाः रोगास्तस्य तु पेयाः स्युरपानस्त्रिस्त्रयाः परं द्विकारपायी स्यादव्वः कालेषु बुद्धिमान् प्रयोगे स्नेहिके त्वेकं वैरेच्यं त्रिचतुः पिबेत् हृत्कण्ठेन्द्रियसंशुद्धिर्लघुत्वं शिरसा शमः यथेरितानां दोषाणां सम्यक् पीतस्य लक्षणम् बाधिर्यम् अन्ध्यं मूकत्वं रक्तपित्तं शिरोभ्रमम् अकाले च अतिपीतश्च धूमाः कुर्यात् उपद्रवान् तत्रेष्टं सर्पिषाः पानं नामन् अञ्जनतर्पणं स्नेहिकं धूमजेदोषे वायुपित्तानुगो यदि शीतं तु रक्तपित्ते स्यात् श्लेष्मपित्ते विरूक्षणं परन्तु ता प्रवक्ष्यामि धूमो येषां विगर्हिताः न विरिक्ताः पिबेत् धूमं न कृते बस्ति कर्मणि न रक्ति न विषेणार्था न शोचन्न च गर्भिणी न श्रमेण मदे नामेन पित्तेन प्रजागरे न मूर्छा भ्रमतृष्णासु न क्षीणेनापि न चषते न मध्ये दुग्धे पीत्वा च न स्नेहं न च माक्षिकं धूमं न भुक्त्वा दध्ना च न रुक्षः क्रुद्ध एव च न तालुशोषे तिमिरे शिरस्याभिहते न शङ्खकेन रोहिण्यां न मेहेन मदात्ये एषु धूमकालेषु मोहात् पिबति यो नरः रोगास्तस्य प्रवर्धन्ते दारुणात् धूमविभ्रमात् धूमयोग्याः पिबेत् दोषे शिरोघ्राणाक्षिसंश्रये घ्राणेन अस्येन कण्ठस्थे मुखेन घ्राणपो वमेत् अस्येन धूमकवलान् पिबन् घ्राणेन न उद्धमेत् प्रतिलोमं गतो हि आशु धूमो हिंस्याद्दिचक्षुषि रुज्वङ्गश्चक्षुस्तच्चेतः सुविष्टस्त्रिपर्ययं पिबेत् छिद्रं पिधाय एकं नासया धूममात्मवान् चतुर्विंशतिकं नेत्रं स्वाङ्गुलिभिर्विरेचने द्वात्रिंशदङ्गुलं स्नेहे प्रयोगे अर्ध्यम् इष्यते ऋजु त्रिकोशफलितं कोरास्त्यग्रप्रमाणितं वस्तिनेत्रसमद्रव्यं धूमनेत्रं प्रशस्यते दुराद्विनिर्गताः परवच्छिन्नो नाडितनुकृतः न इन्द्रियं बाधते धूमो मात्रा कालनिषेवितः यदा चौरश्च कण्ठश्च शिरश्च लघुतां व्रजेत् कफश्च तणुतां प्राप्तः सुपीतं धूममादिशेत् अविशुद्धः स्वरो यस्य कण्ठश्च स कफो भवेत् स्तिमितो मस्तकश्चैवं पीतं धूममादिशेत् तालुमूर्धा च कण्ठश्च शुष्यते परितप्यते तृष्यते मुह्यते जन्तु रक्तञ्च स्रवते अधिकं शिरश्च भ्रमते अत्यर्थं मूर्छा च उपजायते इन्द्रियाणि उपतप्यन्ते धूमे अत्यर्थं निषेविते वर्षे वर्षे अणुतैलञ्च कालेषु त्रिषु नाचरेत् प्रावृच्छरद्वसन्तेषु गतमेघेन बस्तरे नस्य कर्म यथा कालं यो यथोक्तं निषेवते
न तस्य चक्षुर्न घ्राणं न श्रोत्रमुपहन्यते न स्युश्वेता न कपिला केशाश्मश्रूणि मा पुनः न च केशा प्रमुच्यन्ते वर्धन्ते च विशेषता मन्यास्तम्भ शिरशूलम् अर्धितं हनुसङ्ग्रहाः पीनस अर्धावभेदौ च शिरकम्पश्च शाम्यति शिरा शिरकपालानां सन्धया स्नायुकण्डराः नावनप्रीणिताश्चास्य लभन्ते अभ्यधिकं बलं मुखं प्रसन्नोपचितं स्वराः स्निग्धा स्थिरो महान् सर्वेन्द्रियाणां वैमल्यं बलं भवति चाधिकं न चस्य रोगाः सहसा प्रभवन्ति ऊर्ध्वचतुर्जाः जिर्यतश्चोत्तमाङ्गेषु जरा न लभते बलं चन्दन अकुरुणि पत्रं दार्वी त्वक्मधुकं बलां प्रपौण्डरिकं सूक्ष्म एलां विडङ्गं बिल्वमुत्पलं रिबेरमभयं बल्यं त्वक्मस्तु सारिवां स्थिरां जीवन्ति पृश्निपर्णी च सुरदारु शतावरीं हरेणुं बृहतीं व्याघ्रीं सुरभिं पद्मकेशरम् विपाचयेच्छतगुणे माहेन्द्रे विमलयम्बसि तैलाद्दशगुणं शेषं कषायम् अवतारयेत् तेन तैलं कषायेन दशकृतो विपाचयेत् अथास्य दशमे पाके समांशं छागलम्पयः दद्याद्देशोऽणुतैलस्य नावणीयस्य संविधिः अस्य मात्रां प्रयुञ्जित तैलस्य अर्धफलोन्मिताम् स्निग्धस्मिन्नोत्तमाङ्गस्य पिचुना न आवणैस्त्रिभिः त्रयः च सप्ताहम् एतत् कर्म समाचरेत् निवात उष्णसमाचारी हिताशे नियतेन्द्रियाः तैलम् एतत् त्रिदोषगुणम् इन्द्रियाणां बलप्रदं प्रयुञ्जानो यथाकारं यथोक्तात् अश्नुते गुणान् आपोथिताग्रं द्वौ कालो कषायकटुतिक्तकं भक्षे दन्तपवनं दन्तमासान्यबाधयन् निहन्ति गन्धं वैरस्यं जिह्वा दन्तास्य जम्मनं निष्कृष्य रुचिमाधत्ते सद्यो दन्तविशोधनं करञ्जकरवीरार्कमालतीककुभासनाः शस्यन्ते दन्तपवने ये चप्ये एवं विधा द्रुमाः सुवर्णरूप्यताम्राणि त्रपुरीति अमयानि च जिह्वानिर्लेखनानि स्युर्तीक्ष्णान्यनृर्जूनि च जिह्वामूलगतं यच्च मलम् उच्छ्वासरोधि च दुर्गन्ध्यं भजते तेन तस्मात् जिह्वां विनिर्लिखेत् धार्यान्यास्येन वैशद्यरुचिसौगन्ध्यमिच्छिता जातिकटुपूगानां लवङ्गस्य फलानि च कङ्कोलस्य फलं पत्रं ताम्बूलस्य शुभं यथा तथा कर्पूरनिर्यासाः सूक्ष्म एलाया फलानि च हन्वोर्बलं स्वरबलं वदनोपचया पराः स्यात् परं च रसज्ञानम् अन्ये च रुचिरत्तमा न च अस्य कण्ठशोषाः स्यात् न ओष्ठयोः स्फुटनाद्भयं न च दन्ताः क्षयं यान्ति दृढमूला भवन्ति च न शुल्यन्ते न च अम्लेन वृष्यन्ते भक्षयन्ति च पुराणपि खरान् भक्षान् स्थैलगण्डूषधारणात् नित्यं स्नेहादार्द्रशीर्षाः शिरशूलं न जायते न खालित्यं न पालित्यं न केशाः प्रपतन्ति च बलं शिरःकपालानां विशेषेण विवर्धते दृढमूलाश्च दीर्घाश्च कृष्णाः केशा भवन्ति च इन्द्रियाणि प्रसीदन्ति सुत्वक् भवति च अननं निद्रालाभा सुखं च स्यात् मूर्ध्नि तैलनिषेवनात् न कर्णरोगा वातोत्था न मन्याहणुसङ्ग्रहा न उच्चैर्न श्रुतिर्न माधुर्यं स्यात् नित्यं कर्णतर्पणात् स्नेहाभ्यङ्गाद्यथा कुम्भश्चर्मस्नेहविमर्दनात् भवति उपाङ्गादः दक्षश्च दृढा क्लेशसहो यथा तथा शरीरम् अभ्यङ्गादृढं सुत्वक् जायते प्रशान्तमारुतबाधं क्लेशव्यायामसंह स्पर्शनेऽभ्यधिको वायुस्पर्शनं च त्वगाश्रितं त्वच्चश्च परम् अभ्यङ्गस्तस्मात् तं शीलयेत् नराः न च अभिघाता अभिहतं गात्रम् अभ्यङ्गसेविनाः विकारं भजते अत्यर्थं बलकर्माणि वा क्वचित् सुस्पर्शोपचिताङ्गश्च बलवान् प्रियदर्शनाः भवत्यभ्यङ्गनित्यत्वात् नरो अल्पजर एव च खरत्वं स्तब्धतारोक्षं श्रमाः सुप्तिश्च पादयोः सद्यैव उपशाम्यन्ति पादाभ्यङ्गनिषेवणात् जायते सौकुमार्यञ्च बलं स्थैर्यं च पादयोः दृष्टिप्रसादं लभते मारुतश्च उपशाम्यति न च स्याद् गृध्रसि वाताः पादयोः स्फुटनं न शिरास्नायुसङ्कोचाः पादाभ्यङ्गेन पादयोः दौर्गन्ध्यं गौरवं तन्द्रां कण्डुं मलम् अरोचकं स्वेदबिभत्सतां हन्ति शरीरपरिमार्जनं पवित्रं वृष्यम् आयुष्यं श्रमस्वेदमलापहं शरीरबलसन्धानं स्नानम् ओजस्करं परं काम्यं यशस्यम् आयुष्यम् अलक्ष्मीघ्नं प्रहर्षणं श्रीमत्पारिषदं शस्तं निर्मल अम्बरधारणं वृष्यं सौगन्ध्यम् आयुष्यं काम्यं पुष्टिबलप्रदं सौमनस्यम् अलक्ष्मीघ्नं गन्धमाल्यानिसेवनं धन्यं मङ्गल्यम् आयुष्यं श्रीमद् वसनसूदनं हर्षणं काम्यम् ओजस्यं रत्नाभरणधारणं मेध्यं पवित्रम् आयुष्यं लक्ष्मीकलिनाशनं पादयोर्मलमार्गाणां शोचाधानमभिक्ष्णशाः पौष्टिकं वृष्यम् आयुष्यं शुचिरूपविराजनं केशश्मश्रूनखादीनां कल्पनं सम्प्रसादनं चक्षुषं स्पर्शनहितं पादयोर्व्यवसानापहं बल्यं पराक्रमं सुखं वृष्यं पादत्रधारणम् ईतेः प्रशमनं बल्यं गुप्ति अवर्णशङ्करं घर्मानिलरजोऽम्बुघ्नं छत्रधारणम् उच्यते
स्खलतः सम्प्रतिष्ठानं शत्रूणां च निषूदनम् अवष्टम्बमनम् आयुष्यं भयग्नं दण्डधारणं नगरी नगरस्यैव रथस्यैव रथि यथा स्वशरीरस्य मेधावी कृतेषु अवहितो भवेत् भवति चत्र मृत्युपायनिषेवेत् ये स्युर्धर्माविरोधिनः शमम् अध्ययनं चैव सुखम् एवं समश्नुते तत्र श्लोकाः मात्रा द्रव्याणि मात्राञ्च संश्रित्य गुरुलाघवं द्रव्याणां गर्हितो अभ्यासो येषां च शिष्यते अञ्जनं धूमवर्तिश्च त्रिविधा वर्तिकल्पना धूमपानगुणः कालः पानमानं च यस्य यत् व्यापत्तिचिह्नं भैषज्यं धूमो येषां विगर्हितः पेयो यथा यत्मयं च नेत्रं यस्य च यद्विधं नस्य कर्मगुणानस्तकार्याः यच्च यथा यदा वक्षेदन्तपवनं यथा यद्गुणं च यत्तदर्थं याने च स्येन धार्याणि कवलग्रहे तैलस्य ये गुणादिष्टाः शिरस्तैलगुणाश्चर्ये कर्णतैले तथा अभ्यङ्गे पादाभ्यङ्गमार्जने स्नाने वाससि शुद्धे च सौगन्धे रत्नधारणे शौचे संहरणे लोम्ना पादत्रच्छत्रधारणे गुणामात्राशितीय अस्मिंस्तथोक्ता दण्डधारणे इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने मात्राशितयोनां पञ्चमोऽध्यायः समाप्तः। षष्ठोऽध्यायः अथातस्तस्य शिथियमध्यायं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः तस्याशिताद् आहारात् बलं वर्णश्च वर्धते यस्य ऋतुसात्म्यं विदितं चेष्टा आहारव्यापाश्रयम् इह खलु संवत्सरं षडङ्गं ऋतुविभागेन विद्यात् तत्र आद्यतस्य उदगयनम् आदानं च त्रीन् ऋतुशिशिरादीन् ग्रीष्मान्तान् व्यवस्येत् वर्षादीन् पुनर्हेमन्तान्तान् दक्षिणायनं विसर्गेञ्च विसर्गे पुनर्वायवो नातिरुक्षाः प्रवान्ति इतरे पुनरादानेः सोमश्च व्याहतबलाः शिशिराभिर्भारिपा गदाप्यायति शश्वत् अतो विसर्गाः सौम्यः आदानं पुनरग्नेयं तावेतार्कवायु सोमश्च कालस्वभावमार्गपरिगृहीतः कालऋतुरसदोषदेहबलनिर्वृत्तिप्रत्ययभूताः समुपदिश्यन्ते तत्र रविर्भारिरादानो जगतः स्नेहं वायवस्तीव्रवृक्षाश्चोपशोषयन्ताः शिशिरवसन्तग्रीष्मेषु यथाक्रमं रोक्षम् उत्पादयन्तो वृक्षान् रसांस्तिक्तकषायकटुकांशाभिवर्धयन्तो नॄणां दौर्बल्यम् अवहन्ति वर्षाशरदहेमन्तेषु तु दक्षिणाभिमुखे अर्के कालमार्गे मेघवातवर्षा हिम अभिहतप्रतापे शशिनी च अव्याहतबले माहेन्द्रसलिलप्रशान्तसन्तापे जगति अरुक्षारसाः प्रवर्धन्ते अम्ललवणमधुरा यथाक्रमं तथा बलम् उपचीयते नॄणाम् इति भवन्ति च अत्र आदावन्ते च दौर्बल्यं विसर्गादान्नयोर्नॄणां मध्ये मध्यबलं त्वन्ते श्रेष्ठम् अग्ने च निदर्शिते शीते शीतानिलसंस्पर्शसमृद्धो बलिनां बलि पक्ता भवति हेमन्ते मात्रा द्रव्यगुरुक्षमाः स यदा नैन्दनं युक्तं लभते देहजं तदा रसं हिनस्त्यतो वायुः शीतशीते प्रकुप्यति तस्मात् तुषारसमये स्निग्धं ललवणान् रसान् औदुकानुपमांसानां मेद्यानुपयोजयेत् बिलेशयानां मांसानि प्रसाहानां मृतानि च भक्षयेत् मदिरां शीघ्रं मधु चाणुपिबेत् नरः गोरसान्निक्षुकविकृतिरुपसां तैलं नवोदनं हेमन्त्यभ्यसेत् तोयम् उष्णं चायुर्न हीयते अभ्यङ्गोत्सादनं मूर्नि तैलं जेन्ताकमापतपं भजेद् भूमिगृहं च उष्णं गर्भगृहं तथा शीतेषु संवृतं सेव्यं यानं शयनमासनं प्रावारजिनकौशेयप्रवेणे कूतकास्तृडं गुरुष्णवासा दिग्धांगो गुरुणा सदा शयने प्रमदां पीनां विशालोपचितस्तृणीम् आलिङ्ग्य गुरुदिग्धाङ्गी सुप्यात् समदन्तमन्थाः प्रकामं च निषेवेत मैथुनं शिशिरागमे वर्जयदन्नपानानि वातलानि लघूनि च प्रभातं प्रमितम् आहारम् उदमन्थं हिमागमे हेमन्तशिशिरौ तुल्यौ शिशिरे अल्पं विशेषणं रोक्षम् आदानजं शीतं मेघमारुतवर्षजं तस्माद् हेमन्तिका सर्वाः शिशिरे विधिरिष्यते निवातम् उष्णं त्वधिकं शिशिरे गृहमाश्रयेत् कटुतिक्तकषायानि वातलानि लघूनि च वर्जयदन्नपानानि शिशिरे शीतलानि च वसन्ते निश्चिताश्लेष्मादीन् क्रुब्धाभिरीरिताः कायाग्निं बाधते रोगांस्तान् प्रकुरुते भुवन् तस्माद् वसन्ते कर्माणि वमनादीनि कारयेत् गुरु अम्लस्निग्धमधुरं दिवा स्वप्नं च वर्जयेत् व्यायाम उद्वर्तनं धूमं कवलग्रहमञ्जनं सुख अम्बुना शौचविधिं शीलयेत् कुसुमागमे चन्दनागुरुदिग्धाङ्गु यवगोधूमभोजनाः शारभं श्वासम् एनेयं मांसं लाभकपिञ्जलं भक्षयेत् निर्गतं सीधुं पिबेत् माध्विकमेव वा वसन्ते अनुभवे स्त्रीणां काननानां च यौवनं मयूखेर्जगता स्नेहं ग्रीष्मे पेपीयते रवि स्वादुशीतं द्रवं स्निग्धम् अन्नपानं तदाहितं शीतं सशर्करं मन्थं जाङ्गलात् मृगपक्षिणः घृतं पयसशाल्यान्नं भजन् ग्रीष्मेण सीदति मद्यम् अल्पं न वा पेयम् अथवा बहुदकं लवण अम्लकटुष्णानि व्यायामं च विवर्जयेत् दिवा शीतगृहे निद्रां निशि चन्द्रांशुशीतले भजे चन्दनदिग्धाङ्गाः प्रभाते
हर्म्यमस्तके व्यञ्जनैः पाणिसंस्पर्शनैश्चन्दन उदकशीतलैः सेव्यमानो भजेतास्याम् मुक्तामणिविभूषिताः काननानि च शीतानि जलानि कुसुमानि च ग्रीष्मकाले निषेवेत मैथुनाद्विरतो नराः आदानदुर्बले देहे पक्ता भवति दुर्बलाः स वर्षास्वनिलादीनां दूषणैर्बाध्यते पुनः भूबाष्पेण मेघनिस्यन्दात् पाकाद् अम्लाज्जलस्य च वर्षासु अग्निबले क्षीणे कुप्यन्ति पवनादयः तस्मात् साधारणा सर्वा विधिर्वर्षासु सस्यते उदमन्तं दिवा स्वप्नम् अवश्यायं नदीजलं व्यायामम् आतपं चैव व्यवायं चत्र वर्जयेत् पानभोजनसंस्कारान् प्रायशूद्रान्वितान् भजेत् व्यक्ताम्ललवणस्नेहं वातवर्षाकुलेहनि विशेषिते भोक्तव्यं वर्षासु अन्यशान्तये अग्निसंरक्षणवतायव गोधूमशालयाः पुराणजाङ्गलैर्मांसैर्भोज्यो युषैश्च संस्कृतैः पिबेत् शोद्रान्वितं चाल्पं माध्विकारिष्टम् अम्बुवा माहेन्द्रं तप्तशीतं वा कौपं सारसमेव वा प्रघर्षोद्वर्तनस्नानगन्धमाल्यापरो भवेत् लघुशुद्धाम्बरास्थानं भजेत् क्लेदीपार्श्विकम् वर्षाशीतोचिताङ्गानां सहसैर्वार्करश्मिभिः तप्तानामाचितं पित्तं प्रायः शरदि कुप्यति तत्र अन्नपानं मधुरं लघुशीतं सतिक्तकं पित्तप्रशमनं सेव्यं मात्रया सुप्रकाङ्क्षितैः लावान् कपिञ्जलान् एनारुर्भ्राच्छरभान् शशान् शालीन् सयवगोधूमान् सेव्यानाहुर्घनात्यये तिक्तस्य सर्पिषा पानं विरेको रक्तमोक्षणं धाराधरात्तये कार्यम् आतपस्य च वर्जनं वसां तैलमवश्यायम् ओदकानुपामिषां क्षारं दधि दिवा स्वप्नं प्राग्वातं चत्रवर्जये दिवा सूर्यांशुसन्तप्तं निशि चन्द्रांशुशीतलं कालेन पक्वं निर्दोषम् अगस्त्येनाविष्कृतं हंसोदकमिति ख्यातं शारदं विमलं शुचि स्नानपान अवगाहेषु हितम् अम्बु यथामृतं शारदानि च माल्यानि वासांसि विमलानि च शरत्काले प्रशस्यन्ते प्रदोषे च इन्दुरुष्मयाः इति उक्तं ऋतुसात्म्यं यच्चेष्ट आहारभ्यपाश्रयम् उपशेते यथोचित उदकस्सात्म्यं तदुच्यते देशानामामयानां च विपरीतगुणं गुणैः सात्म्यम् इच्छन्ति सात्म्यन्याश्चेष्टं चाद्यमेव च तत्र श्लोकः ऋतावृतौ नृभिः सेव्यमस्सेव्यं यच्च किञ्चन तस्याशितीये निर्दिष्टं हेतुमत् सात्म्यमेव च इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने तस्याशितीयोनां षष्ठोऽध्यायः सप्तमोऽध्यायः अथातो न वेगान् धारणीयम् अध्यायं व्याख्यास्यामः इति स्मः भगवान् आत्रेयः न वेगान् धारयेत् धीमान् जातान् मूत्रपुरुषयोः न रेतसो न वातस्य न छर्दयो शवथोर्न च न उद्गारस्य न जृम्भाया न वेगांशुत्पिपासयोः न बाष्पस्य न निद्राया निःश्वासस्य श्रमेण च एतान् धारयतो जातान् वेगान् रोगा भवन्ति ये पृथक् पृथक् चिकित्सार्थं तान् मे निगदतः शृणु बस्तिमेहनयो शूलं मूत्रकृच्छं शिरोरुजा विनामो वंशण अनाह स्यात्लिङ्गं मूत्रनिग्रहे स्वेद अवगाहन अभ्यङ्गान् सर्पिषस्तवपीडकं मूत्रे प्रतिहते कुर्यात् त्रिविधं बस्तिकर्म च पक्वाशय शिरश्शूलं वातवर्चो अप्रवर्तनं पिण्डिकोद्वेष्टनात्मानं पुरुषे स्याद्विधारिते स्वेदभ्यङ्गवगाहश्च बस्तिकर्म च हितं प्रतिहते वर्चस्य अन्नपानं प्रमादि च मेढ्रे वृष्णयो शूलम् अङ्गमर्दो हृदि व्यथा भवेत् प्रतिहते शुक्रे विबद्धं मूत्रमेव च तत्र अभ्यङ्गोऽवगाहश्च मदिराचरणायुधाः शारीपयो निरुहश्च शस्तं मैथुनम् एव च सङ्गो विन्मुत्रवातानाम् अध्मानं वेदनाक्लमः जठरे वातजश्चान्ये रोगाः स्युर्वातनिग्रहात् स्नेहस्वेदविधिस्तत्र वर्तयो भोजनानि च पानानि बस्तिश्चैव शस्तं वातानुलोमनं कण्डुकोठरुचिव्यङ्गशोथ पाण्ड्वामयज्वराः कुष्ठरुल्लासविसर्पाच्छरदि निग्रहजागदाः भुक्त्वा प्रच्छ्रदनं धूमो लङ्घनं रक्तमोक्षणं वृक्षान्नपानं व्यायामो विरेकश्चत्र शस्यते मन्यास्तम्भशिरशूलम् अर्दितार्धावभेदको इन्द्रियाणां च दौर्बल्यं क्षवतोः स्याद्विधारणात् तत्र ऊर्ध्वजत्रुके अभ्यङ्गा स्वेदो धूमासनावनाः हितं वातग्नम् अन्नं च घृतं च उत्तरभक्तिकं हिक्काश्वासो रुचिकम्पो विबन्धोर्दयोरसः उद्गारनिग्रहात् तत्र हिक्कायस्तुल्यमौषधं विनाम अक्षेपसङ्कोचाः सुप्तिकम्पाप्रवेपणं जृम्भाया निग्रहात् तत्र सर्वं वातग्नमौषधं कारुष्यदौर्बल्यवैवर्ण्यम् अङ्गमर्दो अरुचिर्भ्रमाः शुद्वेगनिग्रहात् तत्र स्निग्धोष्णं लघुभोजनं कण्ठास्य शोषोबाधिर्यं शमस्सादोरुदीप्यथा पिपासानिग्रहात् तत्र शीतं तर्पणमिष्यते प्रतिशायो अक्षरोगश्च रुद्रोगश्च अरुचिर्भ्रमाः बाष्पनिग्रहणात् तत्र स्वप्नो मध्यं प्रियाः कथाः जृम्भङ्गमर्दस्तन्द्रा च शिरोरोगो अक्षिगौरवं निद्राविधारणात् तत्र स्वप्नाः संवहनानि च गुल्महृद्रोगसम्मोहाः श्रमनिश्वासधारणात् जायन्ते तत्र विश्रामो वातज्ञश्च क्रियाहिताः वेगनिग्रहजारोगा य एते परिकीर्तिताः इच्छिस्तेषाम् अनुत्पत्तिं वेगान् एतान् धारयेत्
इमांसु धारयेत् वेगान् हितार्थी प्रेत्य च इह च साहसानाम् अशस्त्राणां मनोवाक्काय कर्मणां लोभशोकभयक्रोधमान वेगान् विधारयेत् नैर्लज्ज ईर्षातिरागाणाम् अभिध्यायाश्च बुद्धिमान् परुषस्यतिमात्रस्य सूचकस्य अनृतस्य च वाक्यस्य अकालयुक्तस्य धारयेत् वेगमुत्थितं देहप्रवृत्तिर्या काचिद् विद्यते परपीडया स्त्रीभोगस्ते हिंसाद्या तस्या वेगान् विधारयेत् पुण्यशब्दो विपापत्वं मनोवाक्काय कर्मणां धर्मार्थकामान् पुरुषाः सुखी भुक्ते चिनोति च शरीरचेष्टा या चेष्टा स्थैर्यार्था बलवर्धिनी देहव्यायामसङ्ख्याता मात्रा यातं समाचरेत् लाघवं कर्म सामर्थ्यं स्थैर्यं दुःखसहिष्णुता दोषक्षयो अग्निवृद्धिश्च व्यायामादुपजायते श्रमक्लमक्षयस्तृष्णा रक्तपित्तं प्रतामकाः अतिव्यायामतः कासो ज्वरश्छर्दिश्च जायते स्वेदागमाश्वासवृद्धिर्गात्राणां लाघवं तथा हृदयाद्य उपरोधश्च इति व्यायामलक्षणम् व्यायामहस्य भाष्य अध्वग्राम्य धर्घर्म प्रजागरान् न उचितान् अपि सेवेत् बुद्धिमानमतिमात्रया एतान् एवं विविधाश्चान्यो अतिमात्रां निषेवते गजं सिंहम् इवाकर्षान् सहसा स विनश्यति अतिव्यवाय भार अध्वकर्म भिश्च अतिकर्षिताः क्रोधशोकभयायासैः क्रान्ता ये च अपि मानवाः बालवृद्धप्रभातश्च ये च उच्चैर्बहुभाषकाः ते वर्जयेच्युर्व्यायामं शुधितास्तृषिताश्चर्ये उचिताद्हिताद्धीमान् क्रमशो विरमेत् नराः हितं क्रमेण सेवेत क्रमश्चत्र उपदिश्यते प्रक्षेपापचयताभ्यां क्रमपादांशिको भवेत् एकान्तरं ततश्चोर्ध्वं हि अन्तरं तत्त्रयन्तरं तथा क्रमेण अपचिता दोषा क्रमेण उपचिता गुणाः सन्तो यान्ति अपुनर्भावम् अप्रकम्प्या भवन्ति समपित्तानिलकपाः केचित् गर्भादिमानवाः दृश्यन्ते वातलाः केचित् पित्तलाः श्लेष्मलास्तथा तेषामनुतराः पूर्वे वातलाद्या सदातुराः दोषाणुशयिता ह्येषां देहप्रकृतिरुच्यते विपरीतगुणस्तेषां स्वस्थवृत्तेर्भिदर्हिताः समसर्वरसं सात्म्यं समधातोः प्रशस्यते द्वे अधाः सप्तशिरसि खाणि स्वेदमुखानि च मलायनानि बाध्यन्ते दुष्टिर्मात्राधिकैर्मलैः मलवृद्धिं गुरुतया लाघवात् मलसंश्रयं मलायानानां बुध्यते सङ्गोत्सार्गादतीव च तान् दोषलिङ्गेरादिश्य व्याधिन् साध्यान् उपाचरेत् व्याधिहेतुप्रतिद्वन्द्वेर्मात्रा कालौ विचारयन् विषमस्वास्थवृत्तानाम् एते रोगास्तथा परे जायन्ते अनातुरस्तस्मात् स्वस्थवृत्तो परो भवेत् माधव प्रथमे मासि नभस्से प्रथमे पुनः साहस्ते प्रथमे चैव हरयेत् दोषसंचयं स्निग्धस्मिन् शरीराणाम् ऊर्ध्वं चाधश्च नित्यशाः बस्ति कर्म ततः कुर्यात् नस्य कर्म च बुद्धिमान् यथाक्रमं यथा योग्यम् अथ ऊर्ध्वं प्रयोजयेत् रसायनानि सिद्धानि वृश्ययोगांशकालवित् रोगास्तथा न जायन्ते प्रकृतिस्थेषु धातुषु धातवाश्चाभिवर्धन्ते जरा मान्द्यम् उपैति च विधिरेष विकाराणाम् अनुत्पत्तौ निदर्शिताः निजानाम् इतरेषां तु पृथक् एव उपदेक्ष्यते ये भूतविषवायवग्निः सम्प्रहारादिसम्भवाः नूनाम् आगन्तवो रोगा प्रज्ञा तेषु अपराध्यति ईर्ष्याशोकभयक्रोध मानद्वेषादयश्रिये मनोविकारास्तेऽपि युक्ताः सर्वे प्रज्ञापराधजाः त्यागाः प्रज्ञापराधानाम् इन्द्रियोपशमस्मृतिः देशकालात्मविज्ञानं सद्वृत्तस्य अनुवर्तनम् आगन्तूनाम् अनुत्पत्तावेशमार्गो निदर्शिताः प्राज्ञाः प्राग् एव तत् कुर्यात् हितं विद्यादात्मनः आप्तोपदेशप्रज्ञानं प्रतिपत्तिश्च कारणं विकाराणाम् अनुत्पत्ताव उत्पन्नानां च शान्तये पापवृत्तवचाः सत्त्वाः सूचकाः कलप्रियाः मर्मोपहासिनो लुब्धाः परवृद्धिद्विषाः शटाः परापवादतर यश्चपला रिपुसेविनाः निर्घृणास्तस्त्यक्तधर्माः परिवर्जा नराधमाः बुद्धिविद्यावयशीलधैर्यस्मृतिसमाधिभिः वृद्धोपसेविनो वृद्धाः स्वभावज्ञा गतव्यथाः सुमुखाः सर्वभूतानां प्रशान्ताः शंसितव्रताः सेव्याः सत्मार्गवक्ताराः पुण्यश्रवणदर्शनाः आहार आचारचेष्टासु सुखार्थी प्रेत्य च इह च परं प्रयत्नम् आतिष्ठेत् बुद्धिमान् हितसेवने न नक्तं दधि भुञ्जित् न चापि घृतशर्करं नामुद्गैषं न क्षोध्रं न उष्णं नामलकैर्विना ज्वर असुरुक पित्त विसर्प कुष्ठ पाण्डवामयभ्रमान् प्राप्नुत्यात्म प्राप्नुयात् कामलां च उग्रां विधिं हित्वा दधि प्रियाः तत्र श्लोकः वेगा वेगसमुत्थाश्च रोगास्तेषां च भेषजं येषां वेगा विधार्याश्च यदर्थं यद् हिताहितम् उचिते च हिते वर्जे सेव्ये च अनुचिते क्रमः यथा प्रकृति च आहारो मलायनगदौषधं भविष्यताम् अनुत्पत्तौ रोगाणाम् औषधं च यत् वर्जाः सेव्याश्च पुरुषा धीमता आत्मसुखार्दिना विधिना दधि सेव्यं च येन यस्माद् अत्रिजाः न वेगानधारणे अध्याये सर्वमेव आदात् मुनिः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने न वेगानधारणीयो नाम सप्तमोऽध्यायः
अष्टमोऽध्यायः अर्थात इन्द्रियोपक्रमणीयम् अध्यायं व्याख्यास्यामः इति अस्माकं भगवान् आत्रेयः इह खलु पंचेन्द्रियाणि पंचेन्द्रियद्रव्याणि पंचेन्द्रियाधिष्ठानानि पंचेन्द्रियार्थाः पंचेन्द्रियबुद्धयो भवन्ति इति युक्तम् इन्द्रियाधिकारे अतीन्द्रियं पुनर्मनः सत्त्वसंज्ञकं चेतः इति आहुरेके तदार्थात्मसम्पदायात् चेष्टाप्रत्ययभूतम् इन्द्रियाणां स्वार्थे इन्द्रियार्थ संकल्प व्यभिचरणात् चयनम् एकम् अस्मिन् पुरुषे सत्वं रजस्तमः सत्वगुणयोगाच्च न च अनेकत्वं न हि एकं हि एककालमनेकेषु प्रवर्तन्ते तस्मात् न एककाला सर्वे इन्द्रियप्रवृत्तिः यद्गुणं च भीक्षणं पुरुषम् अनुवर्तन्ते सत्वं तत् सत्वम् एव उपदिश्यन्ति मुनयो बाहुल्यानुशयात् मनः पुरःसराणि इन्द्रियाणि अर्थग्रहण समर्थानि भवन्ति तत्र चक्षुश्रोत्रं घ्राणं रसनं स्पर्शनम् इति पंचेन्द्रियाणि पंचेन्द्रियद्रव्याणि खं वायुर्ज्योतिरापो भूर् इति पंचेन्द्रियाधिष्ठानानि अक्षिणी कर्णौ नासिके जिह्वा त्वक् च इति पंचेन्द्रियार्थाः शब्दस्पर्शरूपरसगन्धाः पंचेन्द्रियबुद्धयः चक्षुर्बुद्ध्यादिकाः ताः पुनरिन्द्रिय सत्त्वां सन्निकर्षाः क्षणिका निश्चयात्मिकाश्च इति एतत् पंचपञ्चकम् मनो अर्थो बुद्धिरात्मा चैति अध्यात्म द्रव्यगुण संग्रह शुभाशुभ प्रवृत्ति हेतुश्च द्रव्याश्रितं च कर्म यदुच्यते क्रियेति तत्र अनुमानगम्यानां पंचमहाभूत विकार समुदायात्मकान् अपि सताम् इंद्रियाणां तेजश्चक्षुषि खं श्रोत्रे घ्राणे क्षितिः आपो रसने स्पर्शने अनिलो विशेषेण उपपद्यते तत्र यद् आत्मकम् इन्द्रियं विशेषापातत्तदात्मकम् एव अर्थम् अनुगृह्णाति तत्स्वभावाद् विभुत्वाच्च तदर्थति योगो योगमिथ्या योगात् समनस्कम् इन्द्रियं विकृतिम् आपद्यमानं यथा स्वं बुद्ध्योपघाताय संपद्यते सामर्थ्य योगात् पुनः प्रकृतिम् आपद्यमानं यथा स्वं बुद्धिम् आप्यायति मनसस्तु चिन्त्यम् अर्थः तत्र मनसो मनोबुद्धेश्च त एव समान अतिहीन मिथ्या योगाः प्रकृति विकृति हेतवो भवन्ति तत्र इन्द्रियाणां समनस्कानाम् अनुपतप्तानाम् अनुपतापाय प्रकृतिभावे प्रयतितव्यभिर्हेतुभिः तद्यथा सात्मे इन्द्रियार्थसंयोगेन बुद्ध्या सम्यक् अवेक्षावेक्ष कर्मणां सम्यक् प्रतिपादनेन देशकाल आत्मगुणविपरीत उपासनेन चैति तस्मात् आत्महितं चिकीर्षता सर्वेण सर्वं सर्वदा स्मृतिम् आस्थाय सद्वृत्तम् अनुष्ठेयम् तद्भ्यनम् उत्तिष्ठन् युगपत् सम्पादयत्यर्थभयम् आरोग्यम् इन्द्रियविजयं चैति तत् सद्वृत्तम् अखिलेन उपदेक्ष्यामो अग्निवेश तद्यथा देवगो ब्राह्मण गुरु वृद्ध सिद्धाचार्येण चर्येत् अग्निम् उपचरेत् औषधिः प्रशस्त धारयेत् द्वौ कालोपस्पृशेत् मलायनेषु अभीक्षणं पादयोश्च वैमल्यम् आदद्यात् त्रिपक्षस्य केशश्मश्रुलोमनखान् संहारयेत् नित्यम् अनुपतवासाः सुमनः सुगन्धी स्यात् साधुवेषः प्रसिद्धकेशः मूर्धश्रोत्र घ्राण पादतैलनित्याः धूमपाः पूर्वाभिभाषी सुमुखाः दुर्गेषु अभ्युपपत्ता होता यष्टा दाता चतुष्पथानां नमस्कर्ता बलिनाम् उपहर्ता अतिथीनां पूजकाः पितृभ्यः पिण्डदाः काले मितं मधुरार्थवादी वश्यात्मा धर्मात्मा हेताव ईर्ष्युः फलेन ईर्ष्युः निश्चिन्ताः निर्भीकाः रीमान् धीमान् महोत्साह दक्षा क्षमावान् धार्मिकाः आस्तिकाः विनयबुद्धि विद्याभिजन वयोवृद्ध सिद्धाचार्याणाम् उपसिता छत्रीदण्डी मौली सोपनात्को युगमात्र दृग्विचरेत् मंगलाचारशीलाः कुचेलास्थिकण्टका मेध्य केश तुषोत्कर भस्म कपाल स्नान बलिभूमीनां परिहर्ता प्राक्श्रमात् व्यायामवर्जी स्यात् सर्वप्राणिषु बन्धुभूताः स्यात् क्रुद्धानाम् अनुनेता भीतानाम् आश्वासयिता दीनानाम् अभ्युपतां सत्यसन्धाः सामप्रधानाः परपरुष वचन सहिष्णुः अमर्षोघ्नः प्रशम गुणदर्शी रागद्वेष हेतूनां हन्ता च न अनृतं ब्रूयात् न अन्य स्वमाददित न अन्य स्त्रियम् अभिलेषण न अन्य श्रियं न वैरं रोचयेत् न कुर्यात् पापं न पापेऽपि पापी स्यात् न अन्य दोषान् ब्रूयात् न अन्य रहस्यम् आगमयेन् न आधार्मिकैर्न नरेन्द्रैर्दुष्टैः सहासीत् न उन्मत्तैर्न पतितैर्न भ्रूणहन्तुर्भिर्न क्षुद्रैर्न दुष्टैः न
अष्टयाणायान रोहेत न जानुसमं कठिनम आसनम अध्यासित नानास्तीर्णम अनुपहितम अविशालम असमं वा शयनं प्रपद्येत न गिरि विषम अमस्तकेषु अनुच्चरेत न द्रुमम आरोहेत न जल अग्नेर्वेगम अवगाहेत न कुलच्छायाम उपपासित न अग्नि उत्तप्ताम अभितश्चरेत न उच्चैर हसेत न शब्दवन्तं मारुतं मुञ्चेत न अनावृत मुखो जुम्बायां क्षवथुं हस्यं वा प्रवर्तयेत न नासिकां कुष्णीयात् न दातान् विघट्टयेत न नखान् वादयेत न अस्थिन् अभिहन्यात् न भूमिं विलिखेत न छिन्द्यात् तृणं न लोष्टं मुद्गियात् न विगुणाम् अभ्यङ्गिश्चेष्टेत ज्योतिष्यन्न इष्टम इध्यम अशस्तं च नाभिवीक्षेत न हुंकोर्यच्छवं न चेत्याध्व गुरु पूज्य शस्तं छाया माम आक्रमेत न क्षपा स्वरम रसदन चैत्य चत्वर चतुष्पथोपवन श्मशानाघातान्यासेवेत न एकाः शून्यगृहं न च आठवीं अनुप्रविशेत न च पापवृत्तान् श्रीं मित्रभृत्यान् भजेत न उत्तमेर्विरुद्धेत न अपराण उपासित न जिह्वां रोचयेत न अनार्यम् आश्नेत न भयम् उत्पादयेत न साहस अतिस्वप्न प्रजागर स्नान पान अशनान्यसेवेत न ऊर्ध्वजानुश्चिरं तिष्ठेत न व्यालान् अनुपसर्पेन्न दृष्टिर्नु विषाणिनः पुरोवात आतपवश्यायाति प्रवाताञ्जय्यात् कलिं नारभेत न अस्निभृतो अग्निम् उपासित न उच्छिष्टाः नाधाः कृत्वा प्रतापयेत न विगतक्लमो न अनाप्लुतवदनो न नग्न उपस्पृशेत न स्नानदशाट्या स्पृशेत उत्तम अंगम न केशग्राणि अभ्यहन्यात् न उपस्पृश्येत एव वायसे विब्रूयात् न स्पृष्टा रक्षात् पूज्यमङ्गलसु मनसो अभिनिष्क्रामेत न पूज्यमङ्गलान्यपसव्यं गच्छेत न इतराणि उदक्षिणम् न रत्निर्पनिर्नास्नातो न उपहतवसा न जिपित्वा न हुत्वा न देवताभ्यो न निरूप्य पितृभ्यो न दत्त्वा गुरुभ्यो न अतिथिभ्यो न उपाश्रितेभ्यो न अपणिगन्धो नामाली न प्रक्षालितपाणिपादवदनो न शुद्धमुखो न उद्मुखो न विमना न अभक्ता शिष्टा शुचिशुधित परिचरो न पात्रेषु मेध्यासु नादेश न काले न किरण न दत्त्वाग्नम अग्नये न परीक्षितं प्रोक्षोर्न उदकेर्न मन्त्रेणभिमन्त्रितं न कृतस्य न कुत्सितं न प्रतिकूलो पहितम् अन्नम् आददीत् न पर्युषितम् अन्यत्र मांसहरितक शुष्कशाकफलभक्षेभ्यः नाशेषभुक् स्यादन्यत्र दधि मधु लवण सक्तुसर्पिभ्यः न नक्तं दधि भुञ्जित न सक्तुनेका न श्रुत्यात् न निशी न भुक्त्वा न बहुत न विनोदोर्कान्तरितान् न चित्वा द्विर्जे भक्षयेत् न अनुजाः शूयात् नाद्यान्न शयित न वेगितो अन्यकार्यः स्यात् न वायवग्निसलिल सोमार्क द्विज गुरुप्रतिमुखं निष्ठिविकाबर्चो मूत्राण्युत्सृजेत् न पन्थानाम् अवमूत्रयेत् न जनवती नान्नकाले न जपहोम अध्ययन बलिमङ्गलाक्रियासु श्लेष्मसिंहानकं मुञ्चेत् न स्त्रियम् अवजानीत न अतिविश्रभेत न गुह्यम् अनुश्रावयेत् न अधिकुर्यात् न रजस्वलां न आतुरां न मेध्यां न शस्तां नानिष्टरूपाचरोपचारां न दक्षां न दक्षिणां न कामां नान्यकामां नान्यस्त्रियं नान्ययोनिं न योनौ न चैत्यचत्वर चतुष्पथोपवन श्मशान आघात सलिल औषधिर्द्विज गुरु सुरालयेषु न संध्यायोनातिथिषु नाशुचिर्ना जदग्धभेषजो न प्रणीत संकल्पो नानुपस्थित प्रहर्षो नानुभुक्तवात्नात्यशितो न विषमस्त न मूत्रोच्चार पीडितो न श्रम व्यायाम उपवास क्लमाभिहतो नारहसि व्यवायं गच्छेत न सतो न गुरुं परिवदेत न आशुचिरभिचार कर्मचैत्य पूज्य पूजाध्ययनमभिनिर्वर्तयेत न विद्युत्स्वरार्तविषु नाभ्यदुतितासु दिक्षु न अग्निसंप्लवे न भूमिकम्पे न महोत्सवे न उल्कापाते न महाग्रहोपगमने न नष्टचन्द्रायां तिथौ न सन्ध्योर्ना मुखाद् गुरोर्नावपतितं न अतिमात्रं न तान्तं न विस्वरं न अनवस्थितं न अतिद्रुतं न विलम्बितं न अतिक्लीबं न अत्युच्चैर्न अतिनीचैः स्वरैः अध्ययनम् अभ्यस्येत् न अतिसमयं जय्यात् न नियमं भिन्द्यात् न नक्तं न आदेशे चरेत् न सन्ध्यासु अभ्यवहाराध्ययन स्त्री स्वप्नसेवी स्यात् न बालवृद्धलुब्धमूर्खक्लिष्टक्लीबैः सह संख्यं कुर्यात् न मद्यद्यूतवेश्याप्रसङ्गरुचिः स्यात् न गुह्यं विवृण्यात् न क्वचित् अवजानीयात् न हम्माणि
स्यात् न दक्षो न दक्षिणो न असूयकः न ब्राह्मणान् परिबदेत् न गवां दण्डम् उच्चयेत् न वृद्धान् न गुरून् न गणान् न नृपान् वा अधिक्षिपेत् न च अतिब्रूयात् न च बान्धवान् अनुरक्तकृच्छ्राद्वितीय गुह्यज्ञान बहिष्कुर्यात् न अधीरो न अत्युच्छ्रितसत्त्वाः स्यात् न अभूतभृत्याः न विश्रब्धस्वजनः न एकः सुखी न दुःखशीला चरोपचाराः न सर्वविश्रम्भी न सर्वाभिशङ्की न सर्वकालविचारी न कार्याकालमतिपातयेत् न अपरीक्षितम् अभिनिवेशयेत् न इन्द्रियवशगाः स्यात् न च अञ्चलं अणुभ्रामयेत् न च बुद्धीन्द्रियाणाम् अतिभारम् आदद्यात् न च दीर्घसूत्री स्यात् न क्रोधहर्ष आणुबध्नीयात् न शोकम् अणुवसेत् न सिद्धावुत्सेकं यत् चेतना सिद्धौ दैन्यं प्रकृतिम् अभीक्षणं स्मरेत् हेतु प्रभवा निश्चिताः स्यात् हेत्वारम्भनित्यश्च न कृतम् इत्याश्वयेत् न वीर्यं जह्यात् न अपावमदम् अनुस्मरेत् न अशुचिर उत्तमाज्याक्षत तीरकुशसर्षपैरग्निं जुहुयाद आत्मना प्रसारभिरशासनाः अग्निर्मे नापगच्छेत् शशिरादार्युर्मे प्राणादना दधातु विष्णुर्मे बलम आधाधातु इंद्रो में वीर्यं शिवा मां प्रविशन्तवाप आपहिष्वेत्ताभा स्पृशे द्वि परिमृज्योष्टौ पादौ च अभ्युक्ष मूर्धनि खाणी च उपस्पृशेत् हिरात्मानं हृदयं शिरश्च ब्रह्मचर्य ज्ञानदान मैत्री कारुण्य हर्ष उपेक्षा प्रशम परश्च स्याद् इति। तत्र श्लोकाः पंचकमुद्दिष्टं मनो हेतुश्चतुष्टयम् इन्द्रियोपक्रमे अध्याये सद्वृत्तमलिखिलेन च स्वस्थवृत्तं यथोद्दिष्टं यः सम्यग् अनुतिष्ठति यः समाः शतम् अव्यद्यादिति आयुषा न वियुज्यते नृलोकम् आपूरयते यशसा साधुसम्मताः धर्मार्थावेति भूतानां बन्धुताम् उपगच्छति परान् सुकृतिनो लोकान् पुण्यकर्मा प्रपद्यते तस्माद् वृत्तम् अनुष्ठेयम् इदं सर्वेण सर्वदा यच्च अन्यदपि किञ्चित् स्यात् अनुक्तम् इह पूजितं वृत्तं तदपि च त्रेयः सदैव अभ्यनुमन्यते इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने इन्द्रियोपक्रमणियो नाम अष्टमोऽध्यायः इति स्वस्थचतुष्को द्वितीयः। आतुरक्षासूत्र कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां नागाः पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तुनिवासाश्च पान्तु त्वान्ते नमस्कृताः पान्तु त्वान्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः अग्निरक्षतु ते जिह्वा प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन्ते पर्जन्याभिरक्षतु प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षु सूर्य दिशा श्रोत्रे चंद्रमा पातु ते मनः नक्षत्राणि सदा रूपं छायां पान्तु निशास्तवरेतस्त्वप्यायन्त्यापो रोमाणि औषधयस्तथा आकाशं खानिते पान्तु देहं तव वसुन्धरा वैश्वानरस्य पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुः एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि